श्रीसमेतं शान्तं दान्तं महान्तं गुरुगुणभरितं योगिसङ्घैरुपेतं कामक्रोधव्यतीतं कुमतिविरहितं कल्मषाम्भोधिपूतं धीरं भूदेवगीतं शुभजनमहितं धन्यमान्यं विनीतं माध्यन्मायगजेन्द्रपञ्चवदनः प्रख्यातकीर्तिर्महान् श्रीमद्विठ्ठलपादपद्मवधुभः सर्वेष्टचिन्तामणिः निर्व्याजो हृदयाकटाक्षलखितो ज्ञानादिभाग्योज्ज्वलः श्रीब्रह्मण्ययतीन्द्रमस्तकमणिः पायादपायात्समां बिभ्रत्काशाय चैलं विलयतुलसी पङ्कजाक्षादिमालां दूताज्ञानोपजालं ऋतुवचनकरं चारुसौन्दर्यशीलम् आर्त्रत्राणैकलोलं प्रणतमुनिकुलं वैष्णवाग्रानुकूलं ब्रह्मण्यार्यं दयाळुं स्मितमुखकमलं सादरन्तं भजेलं यद्वृन्दावनदर्शनेन नितरां पापानि यान्ति क्षयं यद्वृन्दावननृत्तिका सुविहृता तापत्रयध्वंसिनीं यद्वृन्दावनसेवया भुवि जनः प्राप्नोति विद्यां सुखं सर्वानिष्टनिवृत्तये स्वहतमे ब्रह्मण्यतीर्थो गुरुः कुष्ठश्वेदोरगुल्मक्षयकठिनतरव्याधिवैद्यादिनाथो भूतप्रेतग्रहोच्चाटनकुशलमहामन्त्रमुक्तिर्मुनीन्द्रः सर्वाभीष्टप्रदाता सरसहृदयपुण्यचारित्रनामां भूयात् ब्रह्मण्यतीर्थो गुरुकुलतिलको भूयसे श्रेयसे मे हरिः ओम् श्रीमध्वसन्मदसुधाम्बुधिपूर्णराजम् सेवानुरक्तजनकल्पितकल्पभोजं श्रीविठ्ठलाङ्घ्रिसरश्रीरहमृङ्गराजं ब्रह्मण्यतीर्थगुरुराजमहं नमामि सङ्ख्यावदुत्तमपरिष्कृतसच्चरित्रं कन्मन्दिवंशतिलकं कमनीयगात्रं शान्तं जितेन्द्रियजयं द्विजषट्सपत्न्यं ब्रह्मण्यतीर्थगुरुराजमहं नमामि नानामयार्थजनताभयदानशौर्यं नानादिभाग्यनिलयं धृतरम्यदण्डं ज्ञानप्रदं मयितसर्वपुवादिकाण्डं ब्रह्मण्यतीर्थगुरुराजमहं नमामि वैराग्यविष्णुपदभक्तितपोनिधानं सद्यः गाम्भीर्यधैर्यकविता विनयैकतानं ब्रह्मण्यतीर्थगुरुराजमहं नमामि श्रीमद्रमारमणमूर्त्यपरोक्षभाजं देवस्वभावमणिमादिसुसिद्धिभाजं सर्वागमप्रवचनप्रतिभाप्रभाढ्यं ब्रह्मण्यतीर्थगुरुराजमहं नमामि विप्रमृतं करुणया तमजेव यद्य सद्योहितकलयतदौ च सुमङ्गले त्वं पुत्रप्रसादमरिषद्वरदं तमेनं ब्रह्मण्यतीर्थगुरुराजमहं नमामि आसेतु शीतकुदरान्तमशेषतीर्थ क्षेत्राटनार्जितमहासुकृतं व्रतीन्द्रं कर्मन्दिवृन्दपरिसेवितपादपद्मं ब्रह्मण्यतीर्थगुरुराजमहं नमामि श्रीमद्दशक्षकरपूजितपादपद्मं योगासनस्थनरसिंहमुदारमूर्तिं ध्यायन्तमुत्तमहृदा दुरिताद्रिवज्रं ब्रह्मण्यतीर्थगुरुराजमहं नमामि श्रीविष्णुसद्गुणकथामृतपानतृप्तं शापप्रसादपरशक्तिमतां वरिष्ठं भूतेतनत्रयभयामयशोकतन्त्रं ब्रह्मण्यतीर्थगुरुराजमहं नमामि श्रीपादराजशुभनामकभिक्षुवर्यो मातृष्वसुप्रियसुतो महितस्य यस्य आद्वाद्येकजड्जगजभेदनपञ्चवक्त्रं ब्रह्मण्यतीर्थगुरुराजमहं नमामि व्युत्पादतीर्थोऽपि सौरसरिद्वरादि तीर्थाय पुण्यवरदं सकलाशुभग्नं तापत्रयापहमसङ्गजनेश्वरं तं ब्रह्मण्यतीर्थगुरुराजमहं नमामि यशिष्यमानसतमोहरशिग्मशेजाः यशिष्यमानसतमोहरतिग्मतेजाः सन्तानसम्पदकिलाभ्युदयप्रदातः त्वं श्रीयशोनिधिमपारदयाम्बुराशिं
ब्रह्मण्यतीर्थगुरुराजमहं नमामि यन्नामधेयममलं विधोनोति दुःखं संकीर्तितं सुकृदनन्दसुखं तनोति पापापहं पतितपावनदर्शनं तं ब्रह्मण्यतीर्थगुरुराजमहं नमामि कण्ठोल्लसत्सुलसी कमलाक्षमालं काषायकं प्रवचनं कमनीयशीलं ब्रह्मोद्भपुण्डरुचिरादितरादिमुद्रं ब्रह्मण्यतीर्थगुरुराजमहं नमामि वन्दे तराक्षिहृदयोत्सवमावधानं वन्दारु साधुजनसङ्गनिषेव्यमाणं वृन्दावनस्थितमशेषजनान् पुराणं ब्रह्मण्यतीर्थगुरुराजमहं नमामि श्रीमज्जयध्वजयतीन्द्रकराब्जजात श्रीपुरुषोत्तमेति प्रियशिष्यवर्यं श्रीव्यासतीर्थपरमाश्रमदं प्रसन्नं ब्रह्मण्यतीर्थगुरुराजमहं नमामि नमस्तस्मै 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 महात्मने यत्पादाब्जरजो मूर्ध्ना रत्नवद्धार्यते बुधैः निर्व्याजकरुणापाङ्गो नियमग्नशिरोमणिः परिव्राट्प्रवराचार्यः प्रणतं पातु मां गुरुः प्रपद्य हरिदश्वात्मं शरणं चरणो तव प्रदेहि मे सदष्टार्थं ह्यनिष्टानि हराशु मे सर्वतन्त्रस्वतन्त्रोऽसौ दुर्मतध्वान्तभास्करः ब्रह्मण्यार्यायोस्तु मे सर्वं मे सर्वशास्त्रार्थज्ञानसिद्धये विष्णुप्रसादसञ्जाता विष्णुनुग्रहसिद्धये प्रदक्षिणनमस्कारं करोमि गुरुवर्यते कृपासरित्पते सर्वान् अपराधान् क्षमस्व मे अमोघानुग्रहस्त्वं मे पुमर्थान् प्रादिशाखिलान् पूज्यपादाब्जयुग्माया पावना पारकीर्तये भीतभक्तभयक्षत्रे ब्रह्मण्यगुरवे नमः यो ब्रह्मण्ययतीन्द्रपादकमलद्वन्द्वं स्मरण्यः पठेत् भक्त्या स्तोत्रमिदं पठेदनुदिनं तस्याशुभं भवेत् किन्तु स्यात् सकलार्थसिद्धिरतुला सत्कीर्तिविद्यादिका सत्यसत्यमिदं वचो पुनः प्रीतो भवेत् श्रीपतिः प्रसन्नचेतसे तस्मै प्रपन्नाभयदायिने ब्रह्मण्यगुरुराजाय ब्रह्मविद्गुरवे नमः इति श्रीब्रह्मण्यार्यगुरुस्तोत्रं सुभक्तितः नरसिंहाभिधानेन कृतं श्रीपतिपृष्ठये हरिः ओम् ಒಬ್ಬರು ಒಳಗಡೆ ಹೋಗಿದೆ ಒಂದು ಪಾರ್ಟಿ ಒಳಗಡೆ ಹೋಗಿದೆ ಎದ್ದಿದ್ದಾರೆ ಅವೆಲ್ಲ ಬರ್ತೀನಿ ಅಂದರೆ ಬಾಳೆ ಮಾಡ್ತಾರೆ श्रीगुरुभ्यो नमः हरिः ओं परमगुरुभ्यो नमः श्रीमदानन्दतीर्थभगवत्पादाचार्यगुरुभ्यो नमः हरिः ओं ज्ञानमण्डपे सूर्यां सम्भूत श्री ब्रह्मण्यतीर्थकरकमलसञ्जात दासुराय श्रीमत्सन्निधौ तथा विद्यागुरुसन्निधौ यदद्वैतन्याययुक्तायां जन्मादिकरणे कतिपय अंशान् सन्निधानविज्ञापयितुं निर्देशयामि अनुवादावसरे दोषाः यदि तान् क्षाम्यन्तु इति सम्प्रार्थयामि हरे नमः अथ जन्मादिकरणं जिज्ञासजन्मनः जिज्ञासब्रह्मणः प्रसिद्धलक्षणकथनं प्रथमसूत्रे विहिता इति ब्रह्मजिज्ञासा जन्मासूत्रे क्रियते